ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ सुभाषितानि भाषासु मुख्या मधुरा दिव्या गीर्वाण भारती। भाषासु मुख्या मधुरा दिव्या गीर्वाण भारती। तत्रापि काव्यं मधुरं तस्मादपि सुभाषितम्। तत्रापि काव्यं मधुरं तस्मादपि सुभाषितम्। वागीशाद्याः सुमनसा सर्वार्थानामुपक्रमे। वागीशाद्याः सुमनसा सर्वार्थानामुपक्रमे। यं नत्वा कृतकृत्यास्योस्तं नमामि गजाननम्। यं नत्वा कृतकृत्यास्योस्तं नमामि गजाननम्। शारदा शारदाम्भोजा वदना वदनाम्बुजे। शारदा शारदाम्भोज वदना वदनाम्बुजे। सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। तद्दिव्यमव्ययं धाम सारस्वतमुपास्महे। तद्दिव्यमव्ययं धाम सारस्वतमुपास्महे। यत्प्रसादात् प्रलीयन्ते मोहान्धतमसच्छटाः। यत्प्रसादात् प्रलीयन्ते मोहान्धतमसच्छटाः। रोहणं सूक्तिरत्नानां वन्दे वृन्दं विपश्चिताम्। रोहणं सूक्तिरत्नानां वन्दे वृन्दं विपश्चिताम्। यन्मध्यपतितो नीचः काचोऽप्युच्चैर्महीयते। यन्मध्यपतितो नीचः काचोऽप्युच्चैर्महीयते। अञ्जलिस्थानि पुष्पाणि वासयन्ति करद्वयम्। अञ्जलिस्थानि पुष्पाणि वासयन्ति करद्वयम्। अहो सुमनसां वृत्तिर्वामदक्षिणयोः समा। अहो सुमनसां वृत्तिर्वामदक्षिणयोः समा। यथा चित्तं तथा वाचो यथा वाचस्तथा क्रियाः। यथा चित्तं तथा वाचो यथा वाचस्तथा क्रियाः। चित्ते वाचि क्रियायां च साधूनामेकरूपता। चित्ते वाचि क्रियायां च साधूनामेकरूपता। अपेक्षन्ते न च स्नेहं न पात्रं न दशान्तरम्। अपेक्षन्ते न च स्नेहं न पात्रं न दशान्तरम्। सदा लोकहिते युक्ता रत्नदीपा इवोत्तमा। सदा लोकहिते युक्ता रत्नदीपा इवोत्तमा। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः। तस्मात् तदेव वक्तव्यं वचने का दरिद्रता। तस्मात् तदेव वक्तव्यं वचने का दरिद्रता। सेवितव्यो महावृक्षः फलच्छाया समन्वितः। सेवितव्यो महावृक्षः फलछाया समन्वितः। यदि दैवात् फलं नास्ति छाया केन निवार्यते। यदि दैवात् फलं नास्ति छाया केन निवार्यते। अमन्त्रमक्षरं नास्ति नास्ति मूलमनौषधम्। अयोग्यः पुरुषः नास्ति योजकस्तत्र दुर्लभः। आचारप्रथमो धर्मः इत्येतद्विदुषां वचः। तस्माद्रक्षेत् सदाचारं प्राणेभ्योऽपि विशेषतः। एकेन राजहंसेन या शोभा सरसो भवेत्। एकेन राजहंसेन या शोभा सरसो भवेत्।
न साबकसहस्रेण परितस्तीरवासिना वृत्तं यत्नेन संरक्षेद् वित्तमेति च याति च अक्षीणो वित्ततः क्षीणो वृत्ततस्तु हतो हतः श्रूयतां धर्म सर्वस्वं श्रुत्वा चैवावधार्यताम् आत्मनः प्रतिकूलानि परेषान्न समाचरेत् गुणेष्वेव हि कर्तव्यः प्रयत्नपुरुषैः सदा गुणयुक्तो दरिद्रोऽपि नैश्वरैर्गुणैः समः द्वावेव पुरुषौ लोके सूर्यमण्डलभेदिनी परिव्राड्योगयुक्तश्च रणे चाभिमुखो हतः सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियम् प्रियं च नानृतं ब्रूयात् एष धर्मः सनातनः सर्वदा व्यवहारे स्यात् औदार्यं सत्यता तथा ऋजुता मृदुता चापि कौटिल्यं न कदाचन दानं भोगो नाशस्तिस्रो गतयो भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति न हायनैर्न पलितैर्न वित्तेन न बन्धुभिः ऋषयश्चक्रिरे धर्मं यो नूचानः स नो महान् विपदि धैर्यमथाभ्युदये क्षमा सदसि वाक्पटुता युधि विक्रमः यशसि चाभिरुचिर्व्यसनं श्रुतौ प्रकृतिसिद्धमिदं हि महात्मनाम् गुणागुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः आस्वाद्यतो या प्रवहन्ति नद्यः समुद्रमासाद्य भवन्त्यपेयाः पिबन्ति नद्यः स्वयमेव नाम्भः स्वयं न खादन्ति फलानि वृक्षाः नादन्ति सस्यं खलु वारिवाहाः
परोपकाराय सतां विभूतयः साहित्य संगीत कलाविहीनः साक्षात् पशुपोच्छविषाणहीनः तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनां आरम्भगुर्वीक्षयिणी क्रमेण लघ्वी पुरा वृद्धिमती च पश्चात् दिनस्य पूर्वार्धपरार्धभिन्ना छायेव मैत्री खलसज्जनानाम् यत्रापि कुत्रापि गता भवेयुः हंसा महीमण्डलमण्डनाय हानिस्तु तेषां हि सरोवराणाम् येषां मरालैः सह विप्रयोगः भवन्ति नम्रास्तरवाफलोद्गमैर् नवाम्बुभिर्दूरविलम्बिनो घनाः अनोद्धता सत्पुरुषा समृद्धिभिः स्वभाव एवैष परोपकारिणाम् अनेकशास्त्रं बहुवेदितव्यम् अल्पश्च कालो बहवश्च विघ्नाः यत्सारभूतं तदुपासितव्यम् हंसो यथा क्षीरमिवाम्बुमध्यात् गीर्भिर्गुरूणां परुषाक्षराभिः तिरस्कृता यान्ति नरा महत्त्वम् अलब्धशाणोत्कषणा नृपाणाम् न जातु मौलौ मणयो वसन्ति जितेन्द्रियत्वं विनयस्य कारणम् गुणप्रकर्षो विनयादवाप्यते गुणाधिके पुंसि जनोऽनुरज्यते जनानुरागप्रभवा हि सम्पदः
शास्त्रेषु निष्ठा सहजश्च बोधः प्रागल्भ्यमभ्यस्तगुणा च वाणी कालानुरोधः प्रतिभानवत्वम् एते गुणा कामदुघा क्रियासु जाड्यं धियो हरति सिञ्चति वाचि सत्यम् मानोन्नतिं दिशति पापमपाकरोति चेतः प्रसादयति दिक्षु तनोति कीर्तिम् सत्संगति कथय किं न करोति पुंसाम् प्रारभ्यते न खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्याः विघ्नैर्मुहुर्मुहुरपि प्रतिहन्यमाना प्रारब्धमुत्तमगुणान् परित्यजन्ति प्रारभ्यते न खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्याः विघ्नैर्मुहुर्मुहुरपि प्रतिहन्यमाना प्रारब्धमुत्तमगुणान् परित्यजन्ति मनसि वचसि काये पुण्यपीयूषपूर्णा त्रिभुवनमुपकारा श्रेणिभिः प्रीणयन्तः परगुण परमाणून् पर्वतीकृत्य नित्यम् निज हृदि विकसन्तः सन्ति सन्ता कियन्तः केयूराणि न भूषयन्ति पुरुषं हारा न चन्द्रोज्ज्वला न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजा वाण्येका समलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते
ते खलु भूषणानि सततं वाग्भूषणं भूषणम् श्रीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणम् ये दीनेषु दयालवः स्पृशति यानल्पोऽपि न श्रीमदो ये दीनेषु दयालवः स्पृशति यानल्पोऽपि न श्रीमदो व्यग्राये च परोपकारकरणे हृष्यन्ति ये याचिताः व्यग्राये च परोपकारकरणे हृष्यन्ति ये याचिताः स्वस्थाः सन्ति च यौवनोन्मदमहा व्याधिप्रकोपेऽपि ये स्वस्थाः सन्ति च यौवनोन्मदमहा व्याधिप्रकोपेऽपि ये तैस्तम्भैरिव सुस्थितैः कलिभरा क्लान्ताधरा धार्यते विद्या नाम नरस्य रूपमधिकं प्रच्छन्न गोप्तं धनम् विद्या भोगकरी यशः सुखकरी विद्या गुरूणां गुरुः विद्या भोगकरी यशः सुखकरी विद्या गुरूणां गुरुः विद्या बन्धुजनो विदेशगमने विद्या परा देवता विद्या बन्धुजनो विदेशगमने विद्या परा देवता विद्या राजसु पूज्यते न तु धनं विद्या विहीना पशुः विद्या राजसु पूज्यते न तु धनं विद्या विहीना पशुः रे रे चातक सावधान मनसा मित्राक्षणं श्रूयताम् चातक सावधान मनसा मित्रक्षणं श्रूयताम् अम्भोदा बहवो भवन्ति गगने सर्वेऽपि नैतादृशाः अम्भोदा बहवो भवन्ति गगने सर्वेऽपि नैतादृशाः केचिद्वृष्टिभिरार्द्रयन्ति वसुधां गर्जन्ति केचिद्वृथा केचिद्वृष्टिभिरार्द्रयन्ति वसुधां गर्जन्ति केचिद्वृथा यं यं पश्यसि तस्य तस्य पुरतो मा ब्रूहि दीनं वचः यं यं पश्यसि तस्य तस्य पुरतो मा ब्रूहि दीनं वचः यावत् स्वस्थमिदं शरीरमरुजं यावज्जरा दूरतो यावत्स्वस्थमिदं शरीरमरुजं यावज्जरा दूरतो यावच्चेन्द्रियशक्तिरप्रतिहता यावत् क्षयो नायुषः यावच्चेन्द्रियशक्तिरप्रतिहता यावत् क्षयो नायुषः आत्मा श्रेय
यसि तावदेव विदुषा कार्यप्रयत्नो महान् आत्मश्रेयसि तावदेव विदुषा कार्यप्रयत्नो महान् सन्दीप्ते भवने तु कूपखननं प्रत्युद्यमा कीदृशः सन्दीप्ते भवने तु कूपखननं प्रत्युद्यमा कीदृशः भोगे रोगभयं कुले च्युतिभयं वित्ते नृपालाद्भयम् भोगे रोगभयं कुले च्युतिभयं वित्ते नृपालाद्भयम् माने दैन्यभयं बले रिपुभयं रूपे जराया भयम् माने दैन्यभयं बले रिपुभयं रूपे जराया भयम् शास्त्रे वादभयं गुणे खलभयं काये कृतान्ताद्भयम् शास्त्रे वादभयं गुणे खलभयं काये कृतान्ताद्भयम् सर्वं वस्तुभयान्वितं भुवि नृणां वैराग्यमेवाभयम् सर्वं वस्तुभयान्वितं भुवि नृणां वैराग्यमेवाभयम् सत्यं वक्तुमशेषमस्ति सुलभा वाणी मनोहारिणी सत्यं वक्तुमशेषमस्ति सुलभा वाणी मनोहारिणी दातुं दानवरं शरण्यमभयं स्वच्छं पितृभ्यो जलम् दातुं दानवरं शरण्यमभयं स्वच्छं पितृभ्यो जलम् पूजार्थं परमेश्वरस्य विमलः स्वाध्याययज्ञपरम् पूजार्थं परमेश्वरस्य विमलः स्वाध्याययज्ञपरम् क्षुद्व्याधे फलमूलमस्ति शमनं क्लेशात्मकै किं धनैः शुद्धाये फलमूलमस्ति शमनं क्लेशात्मकै किं धनैः केचिन्नाम वदन्तु कर्णसुखदं गीतं जगज्जीवनम् केचिन्नाम वदन्तु कर्णसुखदं गीतं जगज्जीवनम् केषाञ्चिच्च मतेषु रूपमधिकं सौम्यं जगज्जीवनम् केषाञ्चिच्च मतेषु रूपमधिकं सौम्यं जगज्जीवनम् अस्माकं तु मते यतः सुखकरं गीतादिसञ्जायते अस्माकं तु मते यतः सुखकरं गीतादिसञ्जायते तत्प्रेमैव समर्पणाख्यमुचितं भावो जगज्जीवनम् तत्प्रेमैव समर्पणाख्यमुचितं भावो जगज्जीवनम् मित्रं स्वच्छतया रिपुं नयबलैर्लुब्धं धनैरीश्वरम् मित्रं स्वच्छतया रिपुं नयबलैर्लुब्धं धनैरीश्वरम् कार्येण द्विजमादरेण
युवतिं प्रेम्णा शमैर्बान्धवान् अत्योग्रं स्तुतिभिर्गुरुं प्रणतिभिर्मूर्खं कथाभिर्बुधम् विद्याभीरसिकं रसेन सकलं शीलेन कुर्याद्वशम् विद्याभिरसिकं रसेन सकलं शीलेन कुर्याद्वशम् नागो भाति मदेन कं जलरुहैः पूर्णेन्दुना शर्वरी नागो भाति मदेन कं जलरुहैः पूर्णेन्दुना शर्वरी शीलेन प्रमदाजवेन तुरगो नित्योत्सवैर्मन्दिरम् शीलेन प्रमदाजवेन तुरगो नित्योत्सवैर्मन्दिरम् वाणी व्याकरणेन हंसमिथुनैर्नद्यः सभा पण्डितैः वाणी व्याकरणेन हंसमिथुनैर्नद्यः सभा पण्डितैः सत्पुत्रेण कुलं नृपेण वसुधा लोकत्रयं विष्णुना सत्पुत्रेण कुलं नृपेण वसुधा लोकत्रयं विष्णुना मौनान्मुखः प्रवचनपटुर्वातुलो जल्पको वा धृष्टः पार्श्वे वसति च सदा दूरतश्चाप्रगल्भः क्षान्त्याभीरुर्यदि न सहते प्रायशो नाभिजातः सेवाधर्म परमगहनो योगिनामप्यगम्यः क्वचित् पृथ्वीशय्या क्वचिदपि च पर्यङ्कशयनः क्वचिच्छाकाहारः क्वचिदपि च शाल्योदनरुचिः क्वचित् कन्थाधारी क्वचिदपि च दिव्याम्बरधरो मनस्वी कार्यार्थी न गणयति दुःखं न च सुखम् प्रियप्रायावृत्तिर्विनयमधुरो वाचि नियमः
प्रकृत्या कल्याणी मतिरनवगीता परिचयः पुरो वा पश्चाद्वा तदिदमविपर्यासितरसम् रहस्यं साधूना मनुपधि विशुद्धं विजयते रथस्यैकं चक्रं भुजगयमिता सप्ततुरगा निरालम्बो मार्गश्चरणविकलो सारथिरपि रविर्यात्येवान्तं प्रतिदिनमपारस्य नभसः क्रियासिद्धि सत्त्वे भवति महतां नोपकरणे विद्यातीर्थे जगति विबुधा साधवः सत्यतीर्थे गंगातीर्थे मलिनमनसो योगिनो ध्यानतीर्थे धारातीर्थे धरणिपतयो दानतीर्थे धनाढ्या लज्जातीर्थे कुलयुवतया पातकं क्षालयन्ति श्रेयो नूनं व्रजति स पुमान् शिक्षया वर्धितो यः स्वच्छन्दं यश्चरति स परा भूतिमाप्नोति काले पूज्यो वेणुर्भवति च नतिं प्रापितो भूपतीनाम् अन्यं नृत्योचितमिति करे नर्तका कल्पयन्ति इति सुभाषितानि श्री परमेश्वराय अर्पितानि।